श्रीमते रामानुजाय नमः। श्रीगोदाष्टोत्तरशतनामस्तोत्रम्। गोदादेव्यै नमस्तुभ्यं नित्यायै सततं नमः। भट्टनाथसुतायै ते जगन्मात्रे नमो नमः। ज्ञानभक्तिप्रदायै ते भूषुतायै नमो नमः। यतिराजसहोदर्यै बालायै सततं नमः। श्रीरङ्गनायकी गोदा विष्णुचित्तात्मजा सती। गोपीवेषधरा देवी भूषुता भोगशालिनी। तुलसीकाननोद्भूता श्रीधन्वीपुरवासिनी। भट्टनाथप्रियकरी श्रीकृष्णाहितभोगिनी। आमुक्तमाल्यदा बाला रङ्गनाथप्रिया परा। विश्वम्भरा कलालापा यतिराजसहोदरी। कृष्णानुरक्ता सुभगा सुलभाश्रीः सुलक्षणा। लक्ष्मीप्रियसखी श्यामा दयाञ्चितदृगञ्चला। फाल्गुन्याविर्भवा रम्या धनुर्मासकृतव्रता। चम्पकाशोकपुन्नाग मालती विलसत्कचा। आकारत्रयसम्पन्ना नारायणसमाश्रिता। श्रीमदष्टाक्षरी मन्त्र राजस्थितमनोरथा। मोक्षप्रदाननिपुण मन्त्ररत्नाधिदेवता। ब्रह्मण्यालोकजननी लीलामानुषरूपिणी। ब्रह्मज्ञानुग्रहा माया सच्चिदानन्दविग्रहा। महापतिव्रता विष्णु गुणकीर्तनलोलुपा। प्रपन्नार्तिहरा नित्या वेदसौधविहारिणी। श्रीरङ्गनाथमाणिक्य मञ्जरी मञ्जुभाषिणी। सुगन्धार्थग्रन्थकरी रङ्गमङ्गलदीपिका। ध्वजप्रजाङ्कुशाब्जाङ्क मृदुपादतलाञ्चिता। तारकाकारनखरा प्रबालमृदुलाङ्गुली। कूर्मोपमेयपादोर्ध्व भागा शोभनपाष्णिका। वेदार्थभावविदित तत्त्वबोधाङ्घ्रिपङ्कजा। आनन्दबुद्बुदाकार सुगुल्फा परमाणुका। तेजस्त्रियोज्ज्वलधृत पादाङ्गुलिषुभूषिता। मीनकेतनतूणीर चारुजङ्घाविराजिता। ककुदब्जानुयुग्माढ्या स्वर्णरम्भाभसक्थिका। विशालजघनापीना शुश्रोणीमणिमेखला। आनन्दसागरावर्त गम्भीराम्भोजनाभिका। भास्वत्बलित्रिकाचारु जगत्पूर्णमहोदरी। नवमल्लीरोमराजी सुधाकुम्भायतस्तनी। कल्पमाला निबभुजा चन्द्रखण्डनखाञ्चिता। सुप्रबालाङ्गुलिन्यस्त महारत्नाङ्गुलीयका। नवारुणप्रबालाभ पाणिदेशसमञ्चिता। कम्बुकण्ठी सुचुबुका बिम्बोष्ठी कुन्ददन्तयुक्। कारुण्यरसनिष्यन्दी नेत्रद्वयसुशोभिता। मुक्ता शुचिस्मिता चारु चाम्पेयनिभनासिका। दर्पणाकालविपुल कपोलद्वितयाञ्चिता। अनन्तार्कप्रकाशोद्यन् मणिताटङ्कशोभिता। कोटिसूर्याग्निसङ्कास नानाभूषणभूषिता। सुगन्धवदना शुभ्रुरर्धचन्द्रललाटिका। पूर्णचन्द्राननानील कुटिलालकशोभिता। सौन्दर्यसीमा विलसत् कस्तूरीतिलकोज्ज्वला। धगद्धगायमानोद्यन् मणिसीमन्तभूषणा। जाज्वल्यमानसद्रत्न दिव्यचूडावतंसिका। सूर्यार्धचन्द्रविलसद् भूषणाञ्चितवेणिका। निगन्निगद्रत्नपुञ्ज प्रान्तस्वर्णनिचोलिका। सद्रत्नाञ्चितविद्योतद् विद्युत्पुञ्जाभसाटिका। अत्यर्कानलतेजोधी मणिकञ्चुकधारिणी। नानामणिगणाकीर्ण हेमाङ्गदशुभूषिता। कुङ्कुमागरुकस्तूरी दिव्यचन्दनचर्चिता। शोचितोज्ज्वल्यविविध विचित्रमणिहारिणी। असङ्ख्येयसुखस्पर्श सर्वातिशयभूषणा। मल्लिका पारिजातादि दिव्यपुष्पस्रगञ्चिता। श्रीरङ्गनिलया पूज्या दिव्यदेशसुशोभिता। एवं श्रीरङ्गनायक्या नाम्नामष्टोत्तरं शतम्। यो नरः पठते नित्यं नित्यनिर्वाणसम्पदम्। लब्ध्वा रङ्गपतीर्ताश दाससक्तो भविष्यति। रङ्गीनेत्रसरेण ताडिततनुः शेते स्वयं सुन्दरो। बद्धः सम्पकदामसुस्तनतटी मग्नो जनादीश्वरः। भोगापाटवलज्जया बटमहा धामा फणीन्द्रे पत। द्रङ्गे सस्तव विस्मितेन मनसा गोदे परं तिष्ठति। रङ्गीनेत्रसरेण ताडिततनुः शेते स्वयं सुन्दरो। बद्धः सम्पकदामसुस्तनतटी मग्नो जनादीश्वरः। भोगापाटवलज्जया बटमहा धामा फणीन्द्रे पत। द्रङ्गे सस्तव विस्मितेन मनसा गोदे परं तिष्ठति।